गुजरात, श्री दिनेश चंद्र जेमल भाई अनावाडिया। अहम दिनेश चंद्र जेमलभाई अनावाडिया राज्यसभायाः सदस्यत्वेन निर्वाचितः अस्मि। ईश्वरस्य नाम्ना सपे यद् अहम विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये तथा भारतस्य प्रभुतां अखंडतां च अक्षुणं रक्षिष्यामि तथा यद् पदं ग्रहीतुम् अहम् उद्यतः अस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि। गुजरात, श्री राम